तन्नुत भद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजापतिः पुरुरूपा इह स्युः इन्द्राय पूर्वीरुषसो दुहानाः इन्द्रो यज्वने पृणते च शिक्षति उपेद्ददाति न स्वं मुषायति भूयो भूयो रहिमिदस्य वर्धयन् अभिन्ने खिल्ले निदधाति देवयुम् न तानशन्ति न दभाति तस्करः नैना अमित्रो व्यतिराददर्शति देवागश्च याभिर्यजते ददाति च जोगिस्ताभिः सचते गोपतिः सह नता अर्वारेणुककाटो अश्नुते न सर्गस्कृतत्रमुपयन्ति ता अभि उरुगायमभयन्तस्य ता अनु गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः स जना स इन्द्रः इच्छामि द्रुधा मनसा चिदिन्द्रम् यूयं गावो मेदयता कृशञ्चित् अश्लीलञ्चित् कृणुता सुप्रतीकम् भद्रं गृहं कृणुत भद्रवाचः बृहद्वो वय उच्यते सभासु प्रजावती सूयवसगं मृषन्तीः शुद्धा अपस्सु प्रपाणे पिबन्तीः मावस्तेन ईशतमाघशगं सः परिवोहेति रुद्रस्य वृञ्जात् उपेदमुपपर्जनम् आसु गोषूपपृच्छ्यताम् उपर्षभस्य रेतसि उपेन्द्र तव वीर्ये ॐ शान्तिः शान्तिः शान्तिः।